श्रीगणेशाय नमः। अथ श्री शनिस्तोत्रम्। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसाद सिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः। राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् ध्यावदष्टोत्तरं शतम्। उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः। राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थान गतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। गौतम उवाच मुनीन्द्र सूत तत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्यतमं केतुः ब्राह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृतकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ति
दिवाकरनिशाकरो। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः। पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते। कुलुक्थधान्ये विलिख्येत षट्कोणं मण्डलं शुभं। पद्ममष्टदलं तत्र विलिख्येच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं। ब्राह्मणं क्षोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः। वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपयन्ते नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। जपाकुसुमसङ्काशं काश्यपेयं महाद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। दधिशङ्कुतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमिडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेत्तुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः। ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनद्युते। द्वादशैस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः। गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च। ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः। राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः। कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवम्
सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुतसूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमुत्तमम् सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्यतमं केतोः ब्राह्मणा कीर्तितं पुरा आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशैस्ते महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ते दिवाकरनिशाकरो नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते कुलुक्थधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः नीलं घटं च संस्थाप्य दिवाकर निशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं क्षोत्रियं शान्तं पूजयित्वा कुटुम्बिनम् केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत् दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः
वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः मूलमष्टोत्तरशतं ये जपयन्ते नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत् जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम् दधि शङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणं धरणी गर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम् प्रियङ्गो कलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम् देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमिडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम् नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम् पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेत्तु स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूजयत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् ध्यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्विनिवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः
राहु करालवदन रविचन्द्रभयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा। सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय। कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान्। स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे। इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत्। विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात्। एवं पठेदनुदिनं स्तवराजमेतं मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः सोत्तमोत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमं गुह्यतमं केतोः ब्राह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पंचमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोऽष्टमस्तथा नवमः कृतकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशस्ते महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ति दिवाकरनिशाकरो। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते। कुलुक्थधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरो केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं क्षोत्रियं शान्तं पूजयित्वा कुटुम्बिनं। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपयन्ते नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। दधिशङ्कुतुषाराभं क्षीरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणीगर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च
गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं हिमकुन्दमिडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहं नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम् अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहं पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम् इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो विघ्नशान्तिर्भविष्यति नरनारी नृपाणां च भवेत्तुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम् ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः ॐ शनैश्चरः स्वधाकारे छायाभूसूर्यनन्दनः मार्तण्डजो यमः सौरिः पङ्गुश्च ग्रहनायकः ब्रह्मण्यो क्रूरधर्मज्ञो नीलवर्णो जनाद्युते द्वादशस्तानि नामानि त्रिसन्ध्यं यः पठेन्नरः तस्य पीडां न चैवाहं करिष्यामि न संशयः गोचरे जन्मलग्ने च वाप्स्वन्तर्दशासु च ॐ अस्य श्री राहुस्तोत्रमहामन्त्रस्य वामदेव ऋषिः अनुष्टुप् छन्दः राहुर्देवता राहुप्रसादसिद्ध्यर्थे पाठे विनियोगः कश्यप उवाच शृण्वन्तु मुनयः सर्वे राहुप्रीतिकरं स्तवं सर्वरोगप्रशमनं विषभीतिहरं परं सर्वसम्पत्करं चैव गुह्यमेतदनुत्तमम् आदरेण प्रवक्ष्यामि श्रूयतामवधानतः राहु सूर्यरिपुश्चैव विषज्वाले भयाननः सुधांशुवैरिः श्यामात्मा विष्णुचक्राहितो बले भुजगेशस्तीक्ष्णदष्टः क्रूरकर्मा ग्रहाधिपः द्वादशैस्तानि नामानि नित्यं यो नियतः पठेत् जपत्वा तु प्रतिमां रम्यां शीशजां मासु सुस्थितां नीलैर्गन्धाक्षतः पुष्पैः भक्त्या सम्पूज्य यत्नतः विधिना वह्निमादाय दुर्वान्नाज्याहुतिः क्रमात् तन्मन्त्रेणैव जुहुयात् यावदष्टोत्तरं शतम् उत वैवं भक्तिमान् राहुं प्रार्थयेत् ग्रहनायकं सर्वापद्वी निवृत्त्यर्थं प्राञ्जलिः प्रणतो नरः राहु करालवदन रविचन्द्र भयङ्कर तमोरूप नमस्तुभ्यं प्रसादं कुरु सर्वदा सिंहिकासुत सूर्यारे सिद्धगन्धर्वपूजित सिंहवाह नमस्तुभ्यं सर्वान् रोगान् निवारय कृपाणफलकाहस्त त्रिशूलिन् वरदायक गरलातिगरलास्य गदान्मे नाशयाखिलान् स्वरभानो सर्पवदन सुधाकर विमर्दन सुरासुरवरस्तुत्य सर्वदा त्वं प्रसीद मे इति सम्प्रार्थितो राहु दुष्टस्थानगतोऽपि वा सुप्रीतो जायते तस्य सर्वान् रोगान् विनाशयेत् विषान्न जायते भीतिः महारोगस्य का कथा सर्वान् कामान् वाप्नोति नष्टं राज्यमवाप्नुयात् एवं पठेदनुदिनं स्तवराजमेतं
मत्यः प्रसन्नहृदयो विजितेन्द्रियो यः आरोग्यमायुरतुलं लभते सुपुत्रान् सर्वे ग्रहा विषमगः सुरप्ति प्रसन्नः। गौतम उवाच मुनीन्द्रसूततत्त्वज्ञ सर्वशास्त्रविशारद सर्वरोगहरं ब्रूहि केतुः स्तोत्रमुत्तमम्। सूत उवाच शृणु गौतम वक्ष्यामि स्तोत्रमेतदनुत्तमम् गुह्यतमं केतोः ब्राह्मणा कीर्तितं पुरा। आद्यः करालवदनो द्वितीयो रक्तलोचनः तृतीयः पिङ्गलाक्षस्य चतुर्थो ज्ञानदायकः पञ्चमः कपिलाक्षश्च षष्ठः कालाग्निसन्निभः सप्तमो हिमगर्भश्च धूम्रवर्णोष्टमस्तथा नवमः कृतकण्ठश्च दशमः नरपीठगः एकादशस्तु श्रीकण्ठः द्वादशस्तु गदायुधः द्वादशस्ते महाक्रूरः सर्वोपद्रवकारकः पर्वकाले पीडयन्ते दिवाकरनिशाकरो। नाम द्वादशकं स्तोत्रं केतोरेतन्महात्मनः पठन्ति येन्वहं भक्त्या तेभ्यः केतुः प्रसीदते। कुलुक्थधान्ये विलिख्येत षट्कोणं मण्डलं शुभं पद्ममष्टदलं तत्र विलिख्येच्च विधानतः। नीलं घटं च संस्थाप्य दिवाकरनिशाकरौ केतुं च तत्र निक्षिप्य पूजयित्वा विधानतः। स्तोत्रमेतत् पठित्वा च ध्यायन् केतुं वरप्रदं ब्राह्मणं क्षोत्रियं शान्तं पूजयित्वा कुटुम्बिनम्। केतुः करालवक्त्रस्य प्रतिमां वस्त्रसंयुतां कुम्भादिभिश्च संयुक्तां चित्रातारे प्रदापयेत्। दानेनानेन सुप्रीतः केतुः स्यात् तस्य सौख्यदः वत्सरं प्रयता भूत्वा पूजयित्वा विधानतः। मूलमष्टोत्तरशतं ये जपयन्ते नरोत्तमः तेषां केतुप्रसादेन न कदाचित् भयं भवेत्। जपाकुसुमसङ्कासं काश्यपेयं महाद्युतिं तमोरिं सर्वपापगणं प्रणतोऽस्मि दिवाकरम्। दधि शङ्खतुषाराभं शिरोदार्णवसम्भवं नमामि शशिनं सोमं शम्भोर्मुकुटभूषणम्। धरणी गर्भसम्भूतं विद्युत्कान्ते समप्रभं कुमारं शक्तिहस्तं तं मङ्गलं प्रणमाम्यहम्। प्रियङ्गुकलिकाश्यामं रूपेण प्रतिमं बुधं सौम्यं सौम्यगुणोपेतं तं बुधं प्रणमाम्यहम्। देवानां च ऋषीणां च गुरुं काञ्चन सन्निभं बुद्धिभूतं त्रिलोकेशं तं नमामि बृहस्पतिं। हिमकुन्दमिडालाभं दैत्यानां परमं गुरुं सर्वशास्त्रप्रवक्तारं भार्गवं प्रणमाम्यहम्। नीलाञ्जनसमाभासं रविपुत्रं यमाग्रजं छायामार्तण्डसम्भूतं तं नमामि शनैश्चरम्। अर्धकायं महावीर्यं चन्द्रादित्यविमर्दनं सिंहिकागर्भसम्भूतं तं राहुं प्रणमाम्यहम्। पलाशपुष्पसङ्काशं तारकाग्रहमस्तकं रौद्रं रौद्रात्मकं घोरं तं केतुं प्रणमाम्यहम्। इति व्यासमुखोद्गीतं यः पठेत् सुसमाहितः दिवा वा यदि वा रात्रो
विघ्नशान्तिर्भविष्यति। नरनारी नृपाणां च भवेद्दुः स्वप्ननाशनम् ऐश्वर्यमतुलं तेषामारोग्यं पुष्टिवर्धनम्। ग्रहनक्षत्रजः पीडास्तस्कराग्निसमुद्भवः तः सर्वः प्रशमं यान्ति व्यासो ब्रूते न संशयः।